हरि ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवोधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं च गदिदं तत्तो जायते सर्वं च गदिदं तत्त्वस्तिष्ठति सर्वं च गदिदं त्वयि लयमेष्यति सर्वं च गदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मक त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतर अर्धेन्दुलसितं तारेण रुदम् एतद्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादं सन्धानं संहिता सन्धिशेषा गणेशविद्या गणकऋषिः निःसृतगायत्रीश्छन्द गणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं च लम्बोदरं शूर्पकर्णकं रक्तवासासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति नित्यं सह योगी योगिनावरः नमो व्रातपते नमो गणपते नमः प्रथमपते नमस्ते अस्तु लम्बोदरैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्ते नमः।